शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजम् प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये अगजानन पद्मार्गं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तम् उपास्महे व्यासं वसिष्ठनप्तारं तिक्तपूर्णकल्मषम् पराशरात्मजं वन्दे सुखदातं तपोनिधिम् व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वसिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने तदैकरूपरूपाय विष्णवे सर्वविष्णवे यस्य स्मरणमान्त्रेण जन्तु संसारबन्धनात् विमुच्यते समस्तस्मै विष्णवे प्रभु विष्णवे ॐ नमो विष्णवे प्रभु विष्णवे श्रुत्वध्वर्मनशेषाना पावनानि च सर्वशः युधिष्ठारस्वान्तना वनं पुनरेव व्यभाषताम् किमैकं दैवत्वं लोके किमैकं पारायणम् सुवन्तः कमर्थतः प्राप्नुयुर्मानवः शुभम् को धर्मः सर्वधर्माणां भवतः किं जपन्मुच्युते जन्तु संसारबन्धनात् जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमम् सुवर्णमासहस्रेण पुरुषसतोत्थितः तमेव चेत्ये नित्यं भक्तपुरुषव्ययम् ध्यायं सुवर्णमासश्च इदमानस्तमेव च अनादिनिधानं विष्णुं सर्वलोकमहेश्वरम् लोकाध्यक्षं सर्वदुःखगतिगो भवत् ब्रह्मण्यं सर्वधर्माज्ञां लोकानां कीर्तिवर्धनम् लोकनाथं महाद्भूतं सर्वभूतोद्भवम् एष मे सर्वधर्माणां धर्मो निकमो मतः यद्भक्ष पुण्डरीकाक्षं स वै नश्च नरः सदा परमं यो महात्तेजः परमं यो महात्तपः परमं यो महाद्भूत्मा परमं यो पारायणम् पवित्रं यो मङ्गलानं च मङ्गलम् दैवत्वं देवातनां च यो वितः यतः सर्वाणि भूतानि भवन्यायुगागमे यस्मिश्च प्रलयं यन्ति पुनरेव योगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम्नां सहस्रवेद व्यासो महामुनिः चन्दोनुष्ठात्तदादेव भगवान् देवकीसुतः अमुदाङ्गो बीजं भक्ते देवकीनन्दनः त्रिकामहृदयं तस्य चान्दर्ये विनियुज्यते विष्णुं प्रभु विष्णुं महेश्वरम् अनेकरूपदैन्यज्ञं नमामि पुरुषोत्तमम्।